संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने कति और कियत जैसे प्रश्नवाचक शब्दों के बारे में जानकारी प्राप्त की, उनका प्रयोग कैसे करना है ये भी सीखा। इस पाठ में पहले हम उनका स्मरण करेंगे और फिर उनका अभ्यास भी। नमो नमः। नमो नमः। संस्कृत संभाषणस्य अभ्यासं कुर्वतां भवतां सर्वेषां स्वागतम्। आगच्छन्तु, अद्यापि वयं संभाषणस्य अभ्यासं कुर्मः। पूर्वतनपाठे वयं कति कियत् एतयोः शब्दयोः ज्ञानं प्राप्तवन्तः, तद्विषये अभ्यासमपि कृतवन्तः। इदानीम् आरम्भे तस्य पुनस्मरणं कुर्मः। स्मरन्तु एकवारं। यत्र उत्तरं संख्यात्मकं भवति तत्र कति इत्यस्य उपयोगः करणीयः। यत्र उत्तरं परिमाणात्मकं भवति तत्र कियत् इत्यस्य प्रयोगः करणीयः। एतद् वयं ज्ञातवन्तः। तथापि इदानीं भवन्तः तयोः एकतरस्य प्रयोगं कृत्वा प्रश्नवाक्यानि वदन्तु। कः वदति? कः वदति? भवान् वदति? वदतु। भवतः शिरसि कियत् ज्ञानमस्ति? शिरसि कियत् ज्ञानमस्ति? उत्तमः प्रश्नः। अन्ये पृच्छन्तु। रामः कियत् कष्टम् अनुभूतवान्? उत्तमम्। अहम् उत्तरं न वदामि, भवन्तः केवलं प्रश्नवाचकवाक्यानि वदन्तु। समीचीनम्। अन्ये वदन्तु। रामायणे कति काण्डाः सन्ति? समीचीनम्। वृक्षे कति फलानि सन्ति? अहं न शृणोमि, उच्चैः वदतु। वृक्षे कति फलानि सन्ति? बहु समीचीनम्। हस्ते कति अङ्गुल्यानि सन्ति? अङ्गुल्यः सन्ति। पुनः वदतु। हस्ते कति अङ्गुल्यः सन्ति? समीचीनम्। भवतां कियत् धैर्यमस्ति? बहु समीचीनम्। संस्कृतभाषे कति अक्षराणि सन्ति? संस्कृतभाषायां। पुनः वदतु। संस्कृतभाषायां कति अक्षराणि सन्ति? उत्तमम्। दिल्लीनगरे कति भवनानि सन्ति? श्रीमद्भगवद्गीता कति अध्यायाः सन्ति? भगवद्गीतायां कति अध्यायाः सन्ति? भगवद्गीतायां कति अध्यायाः सन्ति? अध्यायाः सन्ति। पुनः वदतु। भगवद्गीतायां कति अध्यायाः सन्ति? विष्णुदेवस्य कति नामानि सन्ति? भवान् कति फलानि खादितुं शक्नोति? तत्र कति ग्रन्थाः सन्ति? तत्र कति ग्रन्थाः सन्ति? पुनः पृच्छतु। तत्र कति ग्रन्थाः सन्ति? उत्तमम्। भवन्तः इदानीं कति कियत् एतयोः अर्थभेदं सम्यक् ज्ञातवन्तः। इदानीं पुनः एकम् अभ्यासं कुर्मः। अहं प्रथमम् उत्तरवाक्यं वदामि, भवन्तः अनन्तरं प्रश्नवाक्यं पृच्छन्तु। तत्र कति कियत् एतयोः अन्यतरस्य प्रयोगः करणीयः। चिन्तयित्वा उचितं प्रश्नं पृच्छन्तु। पाण्डवाः 5 जनाः। पाण्डवाः कति जनाः? कौरवाः 100 जनाः। कौरवाः कति जनाः? अद्य बहु शैत्यम्। अद्य कियत् शैत्यम्? दशरथस्य 4 पुत्राः। दशरथस्य कति पुत्राः? सिंहः अतीव धैर्यवान्। सिंहः कियत् धैर्यवान्? सप्ताहे 7 दिनानि सन्ति। सप्ताहे कति दिनानि सन्ति? मुखे 32 दन्ताः भवन्ति। मुखे कति दन्ताः भवन्ति? समुद्रे बहु जलम् अस्ति। समुद्रे कियत् जलम् अस्ति? महाभारते 18 पर्वाणि सन्ति। महाभारते कति पर्वाणि सन्ति? अरण्यम् अत्यन्तं भयानकम् अस्ति। अरण्यं
अस्ति सः द्रोणीमितं पायसं पिबति सः कियत् पायसं पिबति अजेयः 30 फलानि खादति अजेयः कति फलानि खादति कर्मकरः अधिकं कार्यं करोति कर्मकरः कियत् कार्यं करोति उत्तमं भवन्तः इदानीं सम्यक् ज्ञातवन्तः एतं विषयं संख्यावाचकशब्दान् भवन्तः जानन्ति एव जानन्ति खलु आम् जानीमः तथापि एकवारं स्मरामः वदन्तु 1 द्वे 3 4 5 6 7 8 9 10 एते सर्वेपि संख्यावाचकशब्दाः इदानीम् अन्यम् एकं नूतनम् अंशं जानीमः अत्र कानिचित् पुस्तकानि सन्ति कति पुस्तकानि सन्ति वयं गणयामः 1 वदन्तु वदन्तु 1 द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट कति पुस्तकानि सन्ति 8 पुस्तकानि सन्ति उत्तमम् 8 पुस्तकानि सन्ति एतत् प्रथमं पुस्तकम् एतत् द्वितीयं पुस्तकं तृतीयं पुस्तकं चतुर्थं पुस्तकं पंचमं पुस्तकं षष्ठं पुस्तकं सप्तमं पुस्तकं अष्टमं पुस्तकं वदन्तु किं प्रथमं पुस्तकं किं द्वितीयम् इति भवन्तः वदन्तु यथा आयुर्वेद ग्रन्थावली प्रथमं पुस्तकं वदन्तु आयुर्वेद ग्रन्थावली प्रथमं पुस्तकं काव्यप्रकाशः काव्यप्रकाशः द्वितीयं पुस्तकम् अमरकोशस्य वातायनम् तृतीयं पुस्तकम् पंचामृतं चतुर्थं पुस्तकम् तर्कामृतं पंचमं पुस्तकम् लघुशब्देन्दुशेखरः षष्ठं पुस्तकम् षष्ठं पुस्तकं षष्ठमं न पुनः वदन्तु लघुशब्देन्दुशेखरः षष्ठं पुस्तकम् सांख्यदर्शनं सप्तमं पुस्तकम् श्रीमद्भगवद्गीता अष्टमं पुस्तकम् इदानीम् एतद्विषये वयम् अन्यमेकम् अभ्यासं कुर्मः अत्र कानिचित् चित्राणि सन्ति कति चित्राणि सन्ति 1 2 3 4 5 षट् सप्त अष्ट नव दश एकादश द्वादश चित्राणि सन्ति इदानीम् अहं प्रश्नं पृच्छामि भवन्तः उत्तरं वदन्तु यथा दीपस्य चित्रं प्रथमं चित्रं मन्दिरस्य चित्रं भवान् वदतु मन्दिरस्य चित्रं तृतीयं चित्रम् उत्तमं भवान् वदतु गायकस्य चित्रं चतुर्थं चित्रम् उत्तमं भवान् वदतु उद्यानस्य चित्रं षष्ठं चित्रम् उत्तमं संशयः अस्ति चेत् गणनां करोतु 1 2 3 उपविशतु भवान् वदतु रामस्य चित्रं कथमं चित्रम् 1 2 3 4 5 6 7 8 9 10 रामस्य चित्रं
दशमं चित्रम् भवती वदतु सिक्थवर्तिकायाः चित्रं वदतु। सिक्थवर्तिकायाः चित्रं पञ्चमं चित्रम्। उत्तमम्। मन्त्रिणः चित्रं। मन्त्रिणः चित्रं सप्तमं चित्रम्। उत्तमम्। भवती वदतु पिपीलिकानां चित्रं। पिपीलिकानां चित्रं द्वितीयं चित्रम्। उत्तमम्। अरण्यस्य चित्रं भवती वदतु। अरण्यस्य चित्रम् अष्टमं चित्रम्। अर्चनस्य चित्रम्, अर्चनं करोति, अर्चनस्य चित्रं भवती वदतु। अर्चनस्य चित्रं नवमं चित्रम्। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अत्र लोकयानसमयसूची अस्ति। लोकयानं, बस् यानं कदा गच्छति इति समयसूची अत्र अस्ति। चेन्नै नगरं प्रति 4 वाहनानि सन्ति। तिरुपतिं प्रति 4 लोकयानानि गच्छन्ति। भवान् वदतु चेन्नै नगरं प्रति प्रथमं यानं कदा अस्ति? चेन्नै नगरं प्रति प्रथमं यानं 7 अस्ति। द्वितीयं यानं कदा अस्ति? द्वितीयं यानं 8 अस्ति। तृतीयं यानं कदा अस्ति? तृतीयं यानं 9:30 अस्ति। चतुर्थं यानं कदा अस्ति? चतुर्थं यानं 20:10 अस्ति। बहु समीचीनं। भवती वदतु तिरुपतिं प्रति प्रथमं यानं कदा अस्ति? तिरुपतिं प्रति प्रथमं यानं 6:00 अस्ति। उत्तमं। द्वितीयं यानं कदा अस्ति? द्वितीयं यानं 7:15 अस्ति। उत्तमं। तृतीयं यानं कदा अस्ति? तृतीयं यानं 4:45 अस्ति। उत्तमं। चतुर्थं यानं कदा अस्ति? चतुर्थं यानं 5:08 अस्ति। प्रथम, द्वितीय, तृतीय आदि क्रमवाचक शब्द हैं। इनका प्रयोग पहला, दूसरा और तीसरे की तरह होता है। नपुंसक लिंग, पुल्लिंग और स्त्रीलिंग तीनों लिंगों में इनका प्रयोग किया जाता है। प्रथमम, द्वितीयम, तृतीयम, चतुर्थम आदि नपुंसक लिंग का रूप हैं। दूसरे अकारांत नपुंसक लिंग शब्दों की तरह ही इनका प्रयोग किया जाता है। अत्र संस्कृतकक्ष्यायां विद्यार्थिनः सन्ति, विद्यार्थिन्यः सन्ति, विद्यार्थिनः सन्ति, विद्यार्थिन्यः अपि सन्ति। अहं गणनां करोमि। संख्यां वदतु। 1 2 3 4 5 6 7 8 8 विद्यार्थिनः सन्ति। कति विद्यार्थिनः सन्ति? 8 विद्यार्थिनः सन्ति। भवतः नाम किं? तिलकः। तिलकः प्रथमः। तिलकः कतमः? तिलकः प्रथमः। अजेयः कतमः? अजेयः द्वितीयः। सुश्रुतः कतमः? सुश्रुतः तृतीयः। विनायकः कतमः? विनायकः चतुर्थः। वामनः कतमः? वामनः पञ्चमः। उत्तमम्। सूर्यमित्रः षष्ठः। सूर्यमित्रः कतमः? सूर्यमित्रः षष्ठः। सुरेन्द्रः कतमः? सुरेन्द्रः सप्तमः। सप्तमः। पुनः वदतु। सुरेन्द्रः सप्तमः। गणेशः कतमः? गणेशः अष्टमः। उत्तमम्। अन्यमपि अभ्यासं कुर्मः। पाण्डवाः 5 जनाः, वयं जानीमः। पाण्डवाः 5 जनाः। तेषु युधिष्ठिरः कतमः? युधिष्ठिरः कतमः? भीमः? अर्जुनः? नकुलः?
सहदेवः उत्तमं। पुल्लिङ्गशब्देषु प्रथमः, द्वितीयः, तृतीयः, चतुर्थः एवं वदामः। अन्यमपि अभ्यासं कुर्मः। विद्यालये भाषणस्पर्धा आसीत्। विद्यालये भाषणस्पर्धा आसीत्। भाषणस्पर्धायां कः प्रथमः वदन्तु? द्वितीयः कः? तृतीयः कः? रणवीरः? राजीवः? रमाकान्तः? षष्ठः। पुनः वदन्तु। पुनः एकम् अभ्यासं कुर्मः। भगवद्गीतायाम् 18 अध्यायाः सन्ति, वयं जानीमः। तत्र प्रथमः अध्यायः कः? सम्यक् दृष्ट्वा वदतु। कर्मयोगः? कर्मसन्न्यासयोगः? ज्ञानविज्ञानयोगः? राजविद्या राजगुह्ययोगः? विभूतियोगः? अब तक तो आप जान गए होंगे कि प्रथमः, द्वितीयः, तृतीयः, चतुर्थः आदि पुल्लिंग रूप हैं। दूसरे अकारांत पुल्लिंग रूपों की तरह ही इनका प्रयोग किया जाता है। वयम् इदानीम् एकं सुभाषितं शृणुमः। आरभन्तेऽल्पमेवाज्ञाः कामं व्यग्रा भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः आरभन्तेऽल्पमेवाज्ञाः कामं व्यग्रा भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः अस्मिन् सुभाषिते सुभाषितकारः सामान्यानां महापुरुषाणां च स्वभावे यत् वैलक्षण्यमस्ति तस्य वर्णनं कृतवान् अस्ति। सामान्याः अज्ञाः किं कुर्वन्ति? यदा ते कार्यस्य आरम्भं कुर्वन्ति, सामान्यस्य कार्यस्य आरम्भं कुर्वन्ति। अल्पमेव आरभन्ते, किन्तु कामं व्यग्राः भवन्ति। लघु कार्यं कर्तुम् आरभन्ते, तावतापि अत्यन्तम् उद्विग्नाः भवन्ति। अग्रे किं करणीयमिति न जानन्ति, बहु कष्टम् अनुभवन्ति। किन्तु महापुरुषाः न तथा। महारम्भाः कृतधियः, ये कृतधियः सन्ति, महात्मानः, महापुरुषाः, ते महतः कार्यस्य आरम्भं कुर्वन्ति, तथापि निराकुलाः तिष्ठन्ति। तेषां कापि चिन्ता न भवति। अत्यन्तं समचित्ततया धैर्येण ते कार्यं निर्वहन्ति। एतदेव तयोः मध्ये वैलक्षण्यम् इति सुभाषितकारः बहु सुन्दरं वर्णितवान् अस्ति। इस सुभाषित का अर्थ ये है कि जो सामान्य मनुष्य होते हैं
वो छोटे छोटे कार्यों को आरंभ करने के बाद बहुत व्याकुल हो जाते हैं, लेकिन महापुरुष बड़े बड़े कार्यों को आरंभ करने के बाद भी जरा भी व्याकुल नहीं होते, वे स्थित प्रज्ञ रहते हैं। ये महापुरुषों की विशेषता है। अहम इदानीम् एकां कथां वदामि, सावधानेन शृण्वन्तु। नन्दनृपतिः मगधदेशे पाटलीपुत्रे शासनं कुर्वन् आसीत्। तेषु एव दिनेषु चाणक्यः चन्द्रगुप्तस्य साहाय्येन पाटलीपुत्रं वशीकर्तुं प्रयत्नं कुर्वन् आसीत्। नन्दनृपतिः एतां वार्तां ज्ञातवान् आसीत्। अतः सः चाणक्यं चन्द्रगुप्तं च निग्रहीतुं सर्वत्र सैनिकान् प्रेषितवान् आसीत्। सैनिकाः सर्वत्र अटन्तः एतयोः अन्वेषणं कुर्वन्तः आसन्। एकस्मिन् दिने चाणक्यः चन्द्रगुप्तेन सह अरण्यमार्गेण कुत्रापि गच्छन् आसीत्। कश्चन सैनिकः कथमपि एतां वार्तां ज्ञातवान्। अतः सः तयोः निग्रहणं करणीयमिति बुद्ध्या अश्वम् आरुह्य वेगेन तेन मार्गेण तयोः अनुधावनं कृतवान्। चाणक्यः कथमपि एतं विषयं ज्ञातवान्। सः यदि समीपम् आगच्छति किं कुर्मः इति तस्य मनसि चिन्ता उत्पन्ना। बहुशीघ्रं सः सैनिकः समीपम् आगतवान् अपि। तदा एव चाणक्यः मार्गपार्श्वे एकं कासारं दृष्टवान्। तस्य मनसि एकः उपायः स्फुरितः। सः अनुक्षणं चन्द्रगुप्तं सूचितवान्, वत्स, भवान् कासारे निमग्नः तिष्ठतु। यावत् अहं न आह्वयामि तावत् भवान् निमग्नः एव तिष्ठतु इत्युक्तवान्। अनुक्षणं चन्द्रगुप्तः कासारे निमग्नः सन् तथैव स्थितवान्। चाणक्यः रजकवेषेण वस्त्रप्रक्षालनं कुर्वन् तत्र स्थितवान्। तावता एव सैनिकः समीपम् आगतवान्। सः रजकवेषधारिणं चाणक्यं दृष्ट्वा पृष्टवान्, भोः, एतेन मार्गेण चाणक्यचन्द्रगुप्तौ गतवन्तौ किं भवान् दृष्टवान् वा इति। चाणक्यः तद् श्रुत्वा उक्तवान्, अहं सम्यक् न जानामि, परन्तु अहं चिन्तयामि इदमिदानीं कश्चन युवकः अत्र आगतवान्, सः कासारे निमग्नः अस्ति। प्रायशः सः चन्द्रगुप्तः एव स्यात्। भवान् शीघ्रं कासारे अन्वेषणं करोतु। यदि सः चन्द्रगुप्तः अस्ति तस्य मस्तकं कर्तयतु इति उक्तवान्। सैनिकः सन्तुष्टः अभवत्। सः अश्वात् अवतीर्णः स्वीयानि वस्त्राणि निष्कास्य खड्गं च पार्श्वे स्थापयित्वा कासारम् अवतीर्णवान्। झटिति चाणक्यः तस्य खड्गं गृहीत्वा तस्य कण्ठं छिन्नवान्। सैनिकः मृतः अभवत्। ततः चाणक्यः उच्चैः चन्द्रगुप्तम् आहूतवान्। वत्स, आगच्छतु इति उक्तवान्। चन्द्रगुप्तः बहिः आगतवान्। अनन्तरं सः सैनिकस्य वेषं धृतवान्। ततः तौ द्वौ अपि तमेव अश्वम् आरुह्य अग्रे गतवन्तौ। मार्गे गमनसमये चाणक्यः चन्द्रगुप्तं पृष्टवान्, वत्स, यदा अहं तं सैनिकम् उक्तवान् चन्द्रगुप्तः कासारे स्यात्, भवान् तस्य मस्तकं कर्तयतु इति उक्तवान्, भवान् किं चिन्तितवान् इति। तदा चन्द्रगुप्तः उक्तवान्, भगवन्, मम तु भवती पूर्णः विश्वासः अस्ति। भवान् यत् करोति तद् मम हिताय एव इति मम 100% विश्वासः अस्ति। अतः अहं सम्पूर्णविश्वासेन तथैव स्थितवान् इति। चन्द्रगुप्तस्य उत्तरं श्रुत्वा चाणक्यः नितरां सन्तुष्टः अभवत्। अहं सत्पात्रस्य एव साहाय्यं कुर्वन् अस्मि इति सः
निश्चिन्तः अभवत्। कथायाः अर्थं ज्ञातवन्तः किल? आम्, ज्ञातवन्तः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ अब समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।